तस्मिन्कार्य निर्योगे प्रमाणं हरितत्तम हनुमान्यतनवास्ताय दुःखस्य यकरो भवाम्। ओम हनुमानंजना सोनुषु वायुपुत्रो महाबल रामेश फल्गुनसकपिंगाक्षो अमित विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् आपदामपहर्तारम्। ओम तस्मिन्कार्य निर्योगे प्रमाणं हरितत्तम हनुमान्यतनवास्ताय दुःखस्य यकरो भवाम्। ओम हनुमानंजना सोनुषु वायुपुत्रो महाबल रामेश फल्गुनसकपिंगाक्षो अमित विक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं